सहिताय नमामि भवां भवानी सहिताय नमामि। हरि ओम विष्णुवे नमः विष्णुवे नमः। समुद्रयतवार तस्मै श्रीयात्मने नमः। हरिं गङ्गणपते ईशो गङ्गमचन्द्रेण परिपूजन्ते श्रीमदः विष्णोः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नः वदनं ध्यायेति सर्वाभिष्णोकल्याणं भाजनं दत्रियायते समाजं निष्कुर्यामि शरणं मरे शङ्खचक्रावरा पाणि द्वारकारण्यस्थिता गोविन्द पुण्य तस्यः चोरभय वज्रभय सर्पभय पिशाचभय राजभय मण्डनार्थे चतुर्वर्ग फलप्राप्ति लाभार्थे अष्टलक्ष्मी योग फलप्राप्ति लाभार्थे प्राप्तलक्ष्मी चिरकालपर्यन्तं संरक्षणार्थे तस्यः भक्तादिनाथमोहगीता श्री राधाकृष्ण पूजायां तस्यः बालः क्रीडायां तस्यः सर्वेषां संपूर्ण फलप्राप्ति हेतवे अद्यः मम दिवानस्य संकल्पामिह शुभं भवतु शुभं भवतु शुभं भवतु। हरिः ओम महाजुजागता दुरमुदे देववृन्दसुरेन्द्रवामित पूर्णितामलोचना सिन्दूरारूढ गन्धमण्डलपाशं कुशधारिण हिरण्यायक केशिनायक पार्वती प्रियानन्दन पार्वती प्रियानन्दन। बोलिए प्रेम श्री गौरी समर्पयामि सचंदनम दिगावस्यम समर्पयामि नमस्कारं च नमो नमः।